भाषा संस्कृतम् अमृतभाषा संस्कृतम् अमृतभाषा संस्कृतम् सुकृति गणकृति परिलसित शुभवरद भाषा भुवन भाषा संस्कृतम् भुवन भाषा संस्कृतम् भरतभूमि परिलसित काव्यमनोज्ञ भाषा संस्कृतम् शास्त्रभाषा संस्कृतम् शास्त्रभाषा संस्कृतम् शास्त्रमृतर्ष भारत राष्ट्रभाषा संस्कृतम् पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम् सपदि परमवैभवम् पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परमवैभवम् सपदि परमवैभवम् पाठयेम व्यक्तियोजकत्वमेव नायकत्वलक्षणम् धर्मसेवकत्वमेव शास्त्रतत्त्वचिन्तनम् स्नेहशक्तिशील शौर्य देशभक्तिभूषितम् साधयेम शीघ्रमेव कार्यकर्तृवन्दनम् पाठयेम संस्कृतम् उच्च नीच जाति राज भेदभाव कारणम् सावरस्य वर्धनेन शान्तिपूर्णजीवनम् बालयोग्यमेतदेव मोक्षदायि दर्शनम् पाठयेम संस्कृतम् नमो नमः। नमो नमः महोदय। श्रूयते श्रूयते। ध्येयमन्त्रं वदामः। अहम् एकां पङ्क्तिं वदामि, अनन्तरम् अनुवादः। पठामि संस्कृतं नित्यम्
वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् अहं चायं पिबामि अहं पुस्तकं पठामि अहं नगरं गच्छामि एषा क्षीरं पिबति एषा क्षीरं पिबति एषा किं करोति एषा क्षीरं पिबति क्षीरमित्यर्थ दुग्धम् एषा चायं पिबति एषा किं करोति एषा चायं पिबति एषा क्षीरं चायं च पिबति एषा किं किं पिबति एषा क्षीरं चायं च पिबति युवकः काशीं गच्छति युवकः कुत्र गच्छति युवकः काशीं गच्छति युवकः अयोध्यां गच्छति युवकः काशीं अयोध्यां च गच्छति युवकः कुत्र कुत्र गच्छति युवकः काशीं अयोध्यां च गच्छति अयोध्यायां न अयोध्याम् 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 अयोध्यां अयोध्याम् युवकः काशीम् अयोध्यां च गच्छति पुनः वदन्तु युवकः युवकः काशीं अयोध्यां गच्छति एषः पत्रिकां पठति एषः किं करोति एषः पत्रिकां पठति एषः सम्भाषणसन्देशं पठति एषः किं पठति एषः सम्भाषणसन्देशं पठति सम्भाषणसन्देशं पठति सम्भाषणसन्देशं पठति एषः सुधर्मां पठति एषः किं करोति एषः सुधर्मां पठति एषः चन्दमामां पठति एषः किं करोति एषः चन्दमामां पठति एषः विश्वस्य वृत्तान्तं पठति एषः किं करोति एषः वृत्तान्तं पठति विश्वस्य वृत्तान्तं पठति
एषः सन्देशं सुधर्मां चन्दमामां विश्वस्य वृत्तान्तं च पठति। एषः किं किं पठति? एषः एषः सन्देशं सुधर्मां चन्दमामां विश्वस्य वृत्तान्तं च पठति। अहं कादम्बरीं रघुवंशं गीताञ्जलिं च पठामि। भवन्तः किं किं पठन्ति वदन्ति वा? अहं कादम्बरी गीताञ्जलि गीताञ्जलि न गीताञ्जलिं আর একটা কি বললো च पठामि। जूली महोदये, भवती किं किं पठति? अहम् ईशोपनिषद् ईशोपनिषदम् अभिज्ञानशाकुन्तलम् किरातार्जुनीयं च पठामि। किरातार्जुनीयं च पठामि। देहलीं काशीं मुम्बईनगरीं च गच्छामि। भवन्तः कुत्र कुत्र गच्छन्ति? शेफालीनाथ महोदये, भवती कुत्र कुत्र गच्छति? अहं कुत्र कुत्र गच्छति? अहं कोलकाता नगरीं बर्धमान नगरीं च शिलीगुड़ी नगरीं गच्छामि। अस्तु। ম্যাম কিছু শুনতে পাচ্ছি না ম্যাম, কিছু শোনা যাচ্ছে না। न श्रूयते वा? श्रूयते। मैम किंचित श्रूयते किंचित न श्रूयते। ম্যাম কিছু শোনা যাচ্ছে না ম্যাম। वदतु। मैम किं शोना जाচ্ছে না। कुत्र कुत्र गच्छन्ति? अस्तु, अहं वीडियो ऑफ करोमि। इदानीं पश्यतु। श्रूयते पूर्वमपि श्रूयते। हा, कुत्र कुत्र गच्छन्ति वदन्ति वा? अहं मन्दिरं विद्यालयं च गच्छामि। भवन्तः कुत्र कुत्र गच्छन्ति? मैम वदामि। अवश्यम्। अहं
गृहं विद्यालयं ग्रन्थागारं च गच्छामि। समीचीन। छंदा बेराजी Yes, ma'am. भवती किं From किं Belur पठति? Math. अहम रामायणं महाभारतं च पठामि। समीचीनं। किं किं खादन्ति वदन्ति वा? अहम् ओदनं व्यञ्जनं सूपं च खादामि। भवन्तः किं किं खादन्ति? अमीय कुमार दास महोदय, भवान् किं किं खादति? अहम अन्यम अन्नं व्यञ्जनं सूपं अन्नम सूपम। अच्छा अच्छा। अहम अन्यम व्यंजनम सूपम खादामि। च खादामि। च खादामि। भवान् किं किं पश्यति? कः वदति? अहं वृक्षं मन्दिरं विद्यालयं च पश्यामि। भवन्तः किं किं पश्यन्ति? वदामि मैम। अवश्यं वदतु। अहं वृक्षाम् आसन्दं पुस्तिकां दूरवाणी च पश्यामि। दूरवाणीं च पश्यामि। समीचीनम्। अस्तु। भवन्तः किं किं जानन्ति? अहं गीतं नृत्यं च जानामि। किं किं खादन्ति? किं किं पठन्ति? किं किम् आनयन्ति? चिन्तयतु, गृहे पूजा अस्ति। भवन्तः किं किं कुर्वन्ति? अहं गङ्गाजलं पुष्पं गन्धवर्तिकां च आनयामि। भवन्तः किं किं कुर्वन्ति? बोलबो? मैं बोलबो? किं किं कुर्वन्ति? अहम गंगाजलम पुष्पम गङ्गाजलं पुष्पम पंच गन्धवर्तिका धूप गंधवर्तिकाम् आनयन्ति। अहं मधुरं लड्डुकं च आनयामि। भिक्षुकः गृहम् आगच्छति। भवन्तः किं किं यच्छन्ति? अहं धनं तण्डुलं च ददामि। भवन्तः किं किं यच्छन्ति? भवान् किं ददाति? भवती किं ददाति? किं ददाति? अहं वस्त्रं धनं च ददामि। अहं वस्त्रं धनं च ददामि। भिन्नं किमपि ददातु। अहं रोटिकां जलं च ददामि। भवन्तः किं किं दातुम् इच्छन्ति? अहं फलं जलं च ददामि। समीचीनम्। वदामि। अवश्यं वदतु महोदय। अहं पुस्तकं वस्त्रं फलं ददामि। फलं च ददामि। একের বেশি যখন হবে তার শেষে একটা চ দিতে হবে। বাংলায় যেটা আমরা লাস্ট শব্দের আগে এবং যোগ করি শেষে। হ্যাঁ ম্যাম। अपरः कः वदति? जनन्याः कृते किं किं भवन्तः यच्छन्ति?
अहं जननी अस्ति, जनन्याः कृते किं किं ददाति? अहं शाटिकां, पुष्पं, फलं, मधुरं च ददामि। भवन्तः किं किं ददति? मैम वदामि। अवश्यं वदतु। अहं सुगन्धिं प्रेमं वस्त्रं च ददामि। समीचीनम्। अपरः कोऽपि? प्रेमं न भवति, प्रेम एव भवति। अत्र प्रेमं न भवति, नपुंसकलिङ्गशब्दः प्रेम एव अस्ति। प्रेम एव। अपरः ये न उक्तवन्तः तेषु कोऽपि? अहं पुस्तिकां लेखनीं शाटिकां च ददामि। समीचीनम्। एषः पत्रिकां पठति। एषः किं करोति? एषः पत्रिकां पठति। एषः किं किं पठति? एषा सन्देशं सुधर्मां चन्द्रमां विश्वस्य वृत्तान्तं च पठति। वृत्तान्तं च पठति। समीचीनम्। वृष्टिः अस्ति, वृष्टिः अस्ति। ম্যাম একটা প্রশ্ন ছিল। वृष्टिः अस्ति। ম্যাম একটা প্রশ্ন করছিলাম। হ্যাঁ ম্যাম বলছি যে এই যে বইগুলোর নাম পরপর বলছি, ওইগুলোর মাঝখানে কি কমা বসবে নাকি কমা না বসেই পরপর লেখা হবে? পরপর লিখবেন, কমা কমা বসবে দেওয়ার না? দরকার না। আচ্ছা ম্যাম। वृष्टिः अस्ति अतः छत्रं स्वीकरोति। वृष्टिः अस्ति अतः छत्रं स्वीकरोति। किमर्थं छत्रं स्वीकरोति? वृष्टिः अस्ति अतः छत्रं स्वीकरोति। शैत्यम् अस्ति, शैत्यम् अस्ति अतः स्वेदकं धरति। किमर्थं स्वेदकं धरति? शैत्यम् अस्ति अतः स्वेदकं धरति। शिरोवेदना अस्ति, शिरोवेदना अस्ति। शिरोवेदना अस्ति अतः गोलिकां स्वीकरोति। शिरोवेदना अस्ति अतः गोलिकां स्वीकरोति। किमर्थं गोलिकां स्वीकरोति? शिरोवेदना अतः गोलिकां स्वीकरोति। ज्वरः अस्ति अतः किं किं करोति, किं किं न करोति वदन्ति वा? वदामि मैम। ज्वरः करति माने ग्रहण करा। हाँ स्वीकरोति माने ग्रहण करा। हाँ हाँ। ज्वरः अस्ति अतः किं किं करोति, किं किं न करोति? ज्वरः ज्वरः अस्ति वदामि।
औषधं खादति विद्यालयः न न गच्छति गच्छति उष्णजलं ज्वरः उष्णजलं अस्ति खादति ज्वरः अस्ति उष्णजलं अतः खादति। विद्यालयं न गच्छति पुनः ज्वरः अस्ति अतः अतः विद्यालयं न गच्छति स्वीकरोति खादामि औषधं सः औषधं खादति स्वीकरोति औषधं खादामि बालकः शालां नाम पाठशालां न गच्छति कारणं पश्यतु शिरोवेदना अस्ति गृहे पूजा अस्ति कथं वाक्यं वक्तव्यं बालकः शालां न गच्छति शिरोवेदना अस्ति तर्हि कथं वाक्यं वदामः शिरोवेदना अस्ति अतः बालकः शालां न गच्छति शिरोवेदना अस्ति अतः बालकः शालां न गच्छति अहं नाम वदामि मौसुमी सर्कार महोदय भवती वदतु सेकेंड सेंटेंस बालकः शालां न गच्छति अतः गृहे पूजा अस्ति गृहे पूजा अस्ति अतः बालकः शालां न गच्छति समीचीनं श्रावन्ती आदक महोदय भवती वदतु मैम পরেরটা বলবো শিক্ষকः ताडयति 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 माने मारा ताडयति अतः बालकः शालां न गच्छति ताडयति माने की मारा मारा सुनंदा घोष महोदय कोरोना भीतिः अस्ति अतः बालकः शालां न गच्छति समीचीनम् अनन्तरं सुकृतिवर्धन महोदय विरामः अस्ति अतः बालकः शालां न गच्छति মহোদয় हाँ কারণ এটা ছিল করোনা ভীতিः হ্যাঁ করোনা ভীতিः ইत्यर्थः किं भवति এই তো সবে করোনা শেষ হলো এখন ভুলে গেছি করোনা করোনা আচ্ছা বিরামः ছুটি विरामः छुट्टी विश्राम छुट्टी एकं कारणम् उक्त्वा यथा बालकः परीक्षायाम् अनुत्तीर्णः भवति बालकः अनुत्तीर्णः भवति कारणं किम् बालकः न पठति अतः अनुत्तीर्णः भवति बालकः सम्यक् न लिखति अतः अनुत्तीर्णः भवति बालकः सर्वदा क्रीडति अतः अनुत्तीर्णः भवति एवं वदन्ति वा बालकः किमर्थम् अनुत्तीर्णः भवति मैं बोलूं बालकः दूरवाणी मैम শুনছো मैम বলবো
मैम न श्रूयते। हरि ओम्। इदानीं श्रूयते? श्रूयते मैम। हा, अस्तु, वदतु। गृहे पूजा अस्ति अतः किं किं कुर्वन्ति? मम गृहे पूजा अस्ति अतः अहम् उपवासं करोमि। मम गृहे पूजा अस्ति अतः अहं पुष्पम् आनयामि। मम गृहे पूजा अस्ति अतः पुरोहितम् आनयामि। समीचीनम्। मम गृहे पूजा अस्ति अतः अहं गङ्गाजलम् आनयामि। मौसुमी सर्कार महोदय एकं वदतु। मम गृहे पूजा अस्ति अतः अहं पूजायां सामग्रीम् आनयामि। आनयामि। नाफिसा खातून महोदय। मम गृहे पूजा अस्ति अतः अहं गन्धवतीम् आनयामि। अतः अहं गन्धवतीकम् आनयामि। अमीय कुमार दास महोदय, भवान् वदतु। मम একটু গন্ডগোল করে ফেললাম, প্রশ্নটা একটু যদি আমি তো গন্ডগোল করে ফেললাম, প্রশ্নটা একবার একটু যদি বলেন। मम गृहे पूजा अस्ति। मम गृहे पूजा अस्ति अतः अहं किं किं करोमि? एकम् उदाहरणम् अहं वदामि। मम गृहे पूजा अस्ति अतः अहं मधुरम् आनयामि। मम गृहे पूजा अस्ति अतः फलद्रव्याणि आनयामि। उत्तमम्। मम गृहे पूजा अस्ति अतः अहं शाटिकां धरामि। ग्रीष्मावकाशः, ग्रीष्मकाले विद्यालये अवकाशः भवति। ग्रीष्मावकाशः अस्ति अतः अहं मातुलालयं गच्छामि। ग्रीष्मावकाशः अस्ति अतः अहं रमितुं गच्छामि। ग्रीष्मावकाशः अस्ति अतः अहं किं किं करोमि इति वदन्ति वा? ग्रीष्मावकाशः अस्ति अतः अहं भ्रमणं करोमि। बुभुक्षा अस्ति, बुभुक्षा अस्ति अतः किं किं कुर्वन्ति? बुभुक्षा अस्ति अतः अहं खाद्यं खादामि। पिपासा अस्ति अतः किं करोति? छन्दबेरा महोदय। किं करोति? पिपासा अस्ति अतः किं करोति? पिपासा अस्ति अतः अहं पिबामि। अहं जलं पिबामि। सिंहः कुत्र वसति? सिंहः जले वसति? बने वसति। गृहे वसति। सिंहः उद्याने वसति? वने वसति। सिंहः वने वसति। वने एव वसति।
सिंहः वने एव वसति। शिशुः रोटिकां न खादति। शिशुः रोटिकां न खादति। शिशुः दोसां न खादति। शिशुः दुग्धम् एव पिबति। शिशुः दुग्धम् एव पिबति। मीनः पर्वते वसति वा? मीनः पर्वते न वसति, जले वसति। जले एव वसति। जले एव वसति। मीनः मार्गे वसति न। मीनः वने वसति न। मीनः जले एव वसति। एव मानेটা কি? ম্যাম এব মানেটা কি? জলে এব বসতি। শুধু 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 জলে বাস করে, শুধু জলেতেই। अहम काफीं न पिबामि। अहम चायं न पिबामि। अहम दुग्धं न पिबामि। अहम कषायम् एव पिबामि। अहम कषायम् एव पिबामि। मैम कषायम माने कि लस्सी? कषायम् एकं हर्बल ड्रिंक भवति। तुलसी पत्रम् इत्यादिकं सर्वं मिश्रितं चूर्णमेकं भवति। अस्तु मैम। अहं रघुवंशम् एव पठामि। अहं शाटिकाम् एव क्रीणामि। एकमेकं वाक्यं वदन्ति वा? अहं रामायणं पठामि। पुनः एकवारम्। अहं रामायणं पठामि। रामायणम् एव पठामि। शुद्ध रामायणी आम्ही पढतो। अहं काशीं न गच्छामि। अहं बेंगलुरु नगरं न गच्छामि। अहं देहली नगरम् एव गच्छामि। मैम वदामि। अहम् ओदनं न खादामि। अहं सूपं न खादामि। अहं रोलम् एव खादामि। किम? रोलम মানে ऐसे मैम ওই ये रोल গুলো আর কি। अस्तु। अनन्तरं मैम बोलबो? वदतु। अहम दुग्धम न पिबामि। अहम चायं न पिबामि। अहम काफीम् एव पिबामि। काफीम् एवं पिबामि। एवं न एव पिबामि। कुत्र एव गच्छति? अहं कोलकाताम् एव गच्छामि। अहं संस्कृतम् एव वदामि। अहम् आङ्ग्लभाषां न वदामि, बङ्गभाषां न वदामि। अहं संस्कृतम् एव वदामि। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत इति
श्रीकृष्णः उक्तवान् इति श्रीकृष्णः उक्तवान् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत इति कः उक्तवान्? इति उक्तवान्। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत इति स्वामी विवेकानन्दः उक्तवान्। स्वराज्यं मम जन्माधिकारः इति कः उक्तवान्? इति बालगंगाधर तिलकः उक्तवान्। अनन्तरं वाक्यं वदतु। अहिंसा परमो धर्म इति बुद्धदेव उक्तवान्। बुद्धदेव उक्तवान्। अनन्तरं जय जवान जय जवान किसान जय इति लाल बहादुर शास्त्री उक्तवान्। बेटी बचाओ बेटी पढ़ाओ इति नरेंद्र मोदी उक्तवान्। अहं वैद्यः अस्मि, अहं शिक्षकः अस्मि, अहं न्यायाधीशः अस्मि। भवान् कः अस्ति? अहं शिक्षिका अस्मि, अहं लेखिका अस्मि, अहं गायिका अस्मि। अहम पाठिका अस्ति। अस्मि হ্যাঁ ম্যাম अस्मि ভুল হয়ে গেছে। अहम पाठिका अस्मि। समीचीनम्। अमिया कुमार दास महोदय, भवान् कः अस्ति? अहं छात्रस्मि। अहं छात्र अस्मि। छात्रः अस्मि। समीचीनम्। छात्रः আর আমরা বলবো ছাত্রা। छात्रा বিসর্গ ছাড়া आकार। इदानीं भवती कः अस्ति वदतु। नाफिसा महोदये, भवती का अस्ति? अहम् एका छात्रा अस्मि। श्रावंती महोदये, भवती का अस्ति? अहम আমি ছবিগুলো দেখে বলবো। अहम वैद्यालय। वदतु कः का अस्ति? मौसुमी पात्रा महोदय, भवती का अस्ति? अहम प्रशासिका अस्मि। स्मिता पित्रा महोदय, अहं नृत्यम् अस्मि। नर्तकी अस्मि। अहं नर्तकी अस्मि। यदि वृष्टिः न भवति तर्हि दुर्भिक्षं न भवति। यदि वृष्टिः न भवति तर्हि दुर्भिक्षं न भवति। यदि अतिवृष्टिः भवति तर्हि सर्वनाशः भवति। यदि अतिवृष्टिः भवति तर्हि सर्वनाशः भवति। यदि गृहे पूजा अस्ति तर्हि किं किं करोति? यदि गृहे पूजा भवति अस्ति तर्हि किं किं करोति?
यदि यदि गृहे पूजा अस्ति तर्हि अहं फलम् आनयामि। तनुश्री सिंह महोदय भवती वदतु। यदि गृहे पूजा अस्ति तर्हि अहम् उपवासं करोमि। यदि गृहे पूजा अस्ति तर्हि अहं रङ्ग वदतु। रङ्गवल्लीं रङ्गवल्लीं निर्मामि। रङ्गवल्लीं रचयामि। रचयामि। यदि गृहे पूजा अस्ति तर्हि अहं मधुरं करोमि। यदि गृहे पूजा अस्ति तर्हि अहं बन्धून् आह्वयामि। यदि गृहे पूजा अस्ति तर्हि अहं तोरणं बध्नामि। तोरणं बध्नामि। মধুরং মানে পায়েস মিষ্টি। মিষ্টি। আর তোরানাম মানে তোরণ মানে হচ্ছে ধরুন বাড়িতে পূজা হলে ওই যে আম পাতা, দড়ির মধ্যে আম পাতা দিয়ে যে চারিদিকে পতাকা বিভিন্ন রকম ভাবে সাজাই। হ্যাঁ আচ্ছা। यदि गृहे पूजा अस्ति यदि अतिवृष्टिः भवति तर्हि ग्रामे किं किं भवति वदन्ति वा? यदि अतिवृष्टिः भवति तर्हि ग्रामे किं किं भवति? यदि अतिवृष्टिः भवति ग्रामे जलं प्रविशति। इतोपि किं किं भवति? यदि ग्रामे अतिवृष्टिः भवति तदा पथा पिच्छले भवति। किञ्चित् उच्चैः वदति वा महोदय? न श्रूयते। यदि ग्रामे अतिवृष्टिः भवति तर्हि पथा पिच्छलो भवति। सरोवर पूर्ण भवति। सरोवर पूर्ण भवति। पूर्णं भवति। इदानीं पूर्णं वाक्यम् एकवारं वदतु। पूर्णं सम्पूर्ण पूर्ण सेंटेंस এটা বললেন। यदि वृष्टिः भवति तर्हि ग्रामे सरोवर पूर्णः भवति। तर्हि ग्रामे सरोवरः पूर्णः भवति। इतोपि यदि वृष्टिः भवति तर्हि इतोपि किं किं भवति? यदि ग्रामे वृष्टि भवति तर्हि फसलं নষ্টটাকে কি বলবো? নষ্টায়তি। श्रूयते महोदय? हरि ओम। श्रूयते? श्रूयते। हरि ओम। श्रूयते। हरि ओम। श्रूयते? श्रूयते मैम, श्रूयते। आमाम्। अस्तु। यदि वृष्टिः भवति तर्हि किं किं भवति? यदि वृष्टि भवति तर्हि पुष्पं ফোটাটাকে কি বলবো? यदि वृष्टि भवति तर्हि মানে ফুল ফোটে তাই বলতে চাইছি। পুষ্পম প্রস্ফুটতি। पुष्पम प्रस्फुटति। मैम बोलबो? आमां वदतु। यदि वृष्टिः भवति तर्हि वर्षा जलेन वृक्षाः सिक्ताः भवन्ति।
আছে ম্যাম? आम् समीचीनम् उत्तमम्। इदानीं यदि परीक्षा आगच्छति तर्हि छात्राः किं किं कुर्वन्ति? यदि परीक्षा आगच्छति तर्हि छात्राः किं किं कुर्वन्ति? यदि परीक्षाः आगच्छति तर्हि छात्राः पाठाभ्यासं करोति, पुनः पुनः लिखति च। नाफिसा महोदय भवती वदतु, यदि वृष्टिः न भवति तर्हि किं किं भवति? यदि अनावृष्टिः भवति तर्हि किं किं भवति? यदि वृष्टिः न भवति तर्हि दुर्भिक्षं भवति। समीचीनम्। अन्ये? यदि वृष्टि न भवति तर्हि जलं কমে যায়, জল কমে যায়, সেটা কিভাবে বলবো? হ্রাসপ্রাপ্তং ভবতি। किं पुनः एकवारं? যদি বৃষ্টিः न ভবতি তর্হি জলাশয়ে জলম হ্রাসম ভবতি। आम् जलाशये जलस्य ह्रासः भवति। समीचीनम्। अनन्तरं पश्यामः। माता अस्ति, पुत्री अस्ति। यथा गुरुः भवति तथा शिष्यः भवति। यथा माता भवति तथा पुत्री भवति। यथा फलं वृक्षः भवति तथा फलं भवति। यथा वृक्षः तथा फलम्। यथा माता तथा पुत्री। यथा कार्यं तथा फलम्। एवं यथा तथा। यथा वृक्षः अस्ति तथा फलानि सन्ति। यथा लता मंगेशकरः गायति तथा अपरः न गायति। यथा सचिन तेंदुलकरः क्रीडति तथा सौरभ गांगुली न क्रीडति। यथा सौरभ गांगुली क्रीडति तथा तथा। यथा दृश्यते तथा लिखति। यद् दृश्यते तत् सः लिखति। यत् तद्। यथा तथा। यथा माता तथा पुत्री, जेमन तेमन। यथा वृक्षः तथा फलम्। वृक्षः यदि सुन्दरः भवति तर्हि सुन्दरं फलं भवति। यदि इदानीं यथा वृक्षः तथा फलं किमर्थम्?
आम्रवृक्षः अस्ति यथा आम्रवृक्षः अस्ति अत्र बीजफलस्य फलं भवति वा आम्रवृक्षः अस्ति आम्रफलम् अस्ति यथा वृक्षः तथा फलम् यथा नीडं तथा विहगः अस्तु यथा यानवाहनम् अस्ति तथा दूषणं भवति यथा सर्वरोऽसि तथा मत्स्य न तद् यत्र तत्र যেমন তেমন यथा तथा যেমন তেমন এখানে ওখানে यत्र तत्र यथा बादलं अस्ति तथा वृष्टिं भवति यथा अग्रजः अस्ति तथा अनुजः अस्ति यथा तथा समीचीनम् यथा पिता अस्ति तथा पुत्रः अस्ति समीचीनम् समयं स्मरन्ति वा समयपाठनम् अभवत् समयस्य पाठनम् पञ्चवादनं षड्वादनं सप्तवादनं स्मरन्ति स्मरामि मैम किम् रमेशः पञ्चवादने उत्तिष्ठति समीचीनम् रमेशः सार्धपञ्चवादने योगासनं करोति अहं सार्धषट्वादने पठामि अस्तु रमेशः সাতটা 15 পাদোন সপ্তবাদেন স্নানম করোতি 7:15 सपाद 15 मिनिट बाकी पादोन 7:30 एकवारं पुनः वदन्ति वा आं मैम रमेशः सपाद सप्तवादेन स्नानं करोति रमेशः 8:00 पत्रिकां पठति श्यामः 8:00 विद्यालयं गच्छति इदानीम् अत्र अस्ति रमेशः 5:30 क्षम्यतां रमेशः कदा उत्तिष्ठति 5:00 रमेशः 5:30तः 6:30 पर्यन्तं योगासनं करोति रमेशः 6:30तः रमेशः 6:30तः 7:00 पर्यन्तं पठति तनुश्री सिंह महोदये भवती वदतु ম্যাম একটা প্রশ্ন যে 7:30 থেকে 8:30 পর্যন্ত পুজো করছে এরকম বলতে গেলে কি বলবো पुनः एकवारं সার্ধ সপ্তবাদনে থেকে যদি অষ্টবাদনে পর্যন্ত পূজা করছে রমেশ তো সেইটা বলতে গেলে কি করব মানে এই টাইম স্প্যানটা বলতে গেলে মানে 7:30 থেকে 8টা পর্যন্ত পুজো করছে
7:30 থেকে সার্ধসপ্তবাদনতः अष्टवादनपर्यन्तं जटा থেকে तत्र सार्धसप्तवादनतः पञ्चवादनतः सार्धपञ्चवादनतः। अच्छा मैम। अहं वदामि। अस्तु। रमेशः 6:30 सप्तवादनं पर्यन्तं ध्यानं वादनपर्यन्तं सप्तवादनपर्यन्तं ध्यानं करोति। ऐसे बोलबो अवश्यम अवश्यम। अहम সপ্তবাদনতः কি যেন হবে 15টা যেন কি হবে 15টা কি হবে सपाद सप्तवादन पर्यन्तं स्नानं सपाद सप्तवादन पर्यन्त स्नानं करामि। स्नानं करोति नाকি करामि स्नानं अहम च करोमि अहं सप्तवादनतः सप्तवादनपर्यन्तं स्नानं करोमि। इदानीं रमेशः सार्धषड्वादनपर्यन्तं सप्तवादनपर्यन्तं ध्यानं करोति। सप्तवादनतः सप्तवादनपर्यन्तं স্নানম করোতি। তাহ পর্যন্তম, যেখান থেকে যটা থেকে সেখানে তহ, আর যটা পর্যন্ত সেখানে পর্যন্তম। अस्तु अस्तु मैम। তো আর একবার বলবেন কি বললেন? एषः कदा कदा किं किं करोति वदति वा? कदा कदा किं किं करोति? वदामि। सार्ध अष्टवादनतः नववादनपर्यन्तम् अल्पाहारं करोमि। न करोमि न, एषः करोति। एषः करोति। अच्छा। रमेश सार्ध नववादन कार्यालयं गच्छति। না, সার্ধ নববাদনী। যখন আমি বলছি এই সময়ে, কটায় ওঠো? সার্ধ নববাদনী, 5টার সময়তে, 9:30টার সময়তে। তাহলে সার্ধ নববাদনী কার্যালয়ম গচ্ছতি। তারপরটা एषः सार्धदशवादने चायं पिबति। रमेशः सार्धदशवादनतः सार्धपञ्चवादनपर्यन्तं कार्यं करोति। अनन्तरं भोजनम्। एषः 1वादनतः सार्ध-1वादनपर्यन्तं भोजनं करोति।
रमेशः करोति, सः करोति, किन्तु उत्तम पुरुष अहं करोमि, अहं पठामि, अहं खादामि, अहम गच्छामि, अहं भोजनं करोमि, अहं कार्यं करोमि, किन्तु रमेशः कार्यं करोति। अद्य आरभ्य अहं प्रतिदिनं ध्यानं करोमि। अद्य आरभ्य प्रतिदिनं पत्रिकां पठामि। अद्य आरभ्य प्रतिदिनं वायुविहारं करोमि। अद्य आरभ्य प्रतिदिनं पूजां करोमि। भवन्तः अद्य आरभ्य किं किं कुर्वन्ति वदन्ति वा? अद्य आरभ्य अहं प्रतिदिनं एक बार स्पेलिंग का देखेंगे। आरभ्य अद्य आरभ्य प्रतिदिनं अहं पूजां करोमि। अद्य आरभ्य प्रतिदिनं अहं संस्कृतं पठामि। अद्य आरभ्य इतोपि किं किं कुर्वन्ति? अहम् अद्य आरभ्य संस्कृतेन सम्भाषणं करोमि। अहम् अद्य आरभ्य प्रतिदिनं 5 उत्तिष्ठामि। अद्य आरभ्य रामः आञ्जनेयस्य कृते अङ्गुलीयकं ददाति। रामः कस्य कृते अङ्गुलीयकं ददाति? कस्याः कृते अङ्गुलीयकं ददाति? रामः आञ्जनेयस्य कृते अङ्गुलीयकं ददाति। कस्याः न कस्य? रामः आञ्जनेयस्य कृते अङ्गुलीयकं ददाति। रामः कस्य कृते अङ्गुलीयकं ददाति? ম্যাম অঞ্জনীর পুত্র বলে কি হনুমানকে আঞ্জনেয় বলা হচ্ছে? कर्णः ब्राह्मणस्य कृते कवचं ददाति। कर्णः कस्य कृते किं ददाति? कर्णः ब्राह्मणस्य कृते कवचं ददाति। ম্যাম কৃতে মানেটা কি? ব্রাহ্মণের জন্য। रमेशः गोपालस्य कृते मधुरं ददाति। रमेशः कस्य कृते मधुरं ददाति? रमेशः गोपालस्य कृते मधुरं ददाति। अपरः कोऽपि? रमेशः शिक्षकस्य कृते सुधाखण्डं ददाति। अहं शिक्षकस्य कृते सुधाखण्डं ददामि। रमेशः थर्ड सेंटेंस कः वदति? रमेशः वैद्यस्य कृते धनं ददाति। अनन्तरम् अहं वैद्यस्य कृते धनं ददामि। अहं प्रशान्तस्य कृते पुण्यकं ददामि। अनन्तरम् अहं सुनीलस्य कृते कन्दुकं ददामि। अहम प्रशांत मैम अहम এটা কি প্রশান্ত? ম্যাম এই উচ্চারণটা কি হবে? किमिति पुनः एकवारं?
पिता ददाति। कः ददाति? पिता। पिता पिता पुत्र्याः कृते उपायनं ददाति। पुत्री पुत्र्याः पुत्री पुत्र्याः पुत्र्याः कृते पिता पुत्र्याः कृते उपायनं ददाति। पिता कस्याः कृते उपायनं ददाति? पिता पुत्र्याः कृते उपायनं उपायनं ददाति। ददाति। उपायनं ददाति। व्यासः মহাভারতম লিখিতবান। একটা কাজ যখন শেষ হয়ে যায়, লেখা কাজ শেষ হয়ে গেছে অতীত। व्यासः মহাভারতম লিখিতবান। व्यासः किं कृतवान्? व्यासः महाभारतं लिखितवान्। कृष्णः नवनीतं खादितवान्। रामः अरण्यं गतवान्। चायं चषकं पीतवान्। पठति पठितवान्। खादति खादितवान्। क्रीडति क्रीडतिवान् क्रीडितवान्। पतति पतितवान् पतितवान्। नयति नीतवान्। पिबति पीतवान् लिखितवान् लिखति लिखितवान् लिखितवान्। सर्वे मिलित्वा एकवारं पठन्ति वा? पठति पठितवान्। खादति खादितवान्। क्रीडितवान्। पतति पतितवान्। नयति नीतवान्। पिबति पीतवान्। लिखति लिखितवान्। गच्छति गतवान्। मिलति मिलितवान्। हसति हसितवान्। ददाति दत्तवान्। लिखति लिखितवान्। त्यजति त्यक्तवान्। मरोति मरितवान्। करोति कृतवान्। विनोति स्तुवान्। जानाति ज्ञातवान्। पश्यति ज्ञातवान्। पृच्छति पृच्छतवान्। उपविशति उपविशतिवान्। उत्तिष्ठति उत्थितवान्। उत्थितवान्। उत्थितवान् उत्थितवान् वदन्तु। उत्थितवान्। उत्थितवान् उत्थितवान्। उत्थितवान्। इदानीं कः कः किं किं कृतवान् वदन्ति वा? आं महोदय। कः पृष्टवान्? बालकः पठितवान्। बालकः पश्यवान्। अस्तु अहं खादितवान्। बालकः क्रीडितवान्। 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 रामः पीतवान्। पुष्पाणि पतितवान्। शिशुः पतितवान्। शिशुः पतितवान्। शिशुः पतितवान्। पतितवान्। अहं रामेण सह मिलितवान्। युवती पुस्तकं पठितवती। युवकः पठितवान्। युवकः पठितवती।
मैम न श्रूयते। मैम न श्रूयते। पुंलिंगे पठितवान् पीतवान्, स्त्रीलिंगे पीतवती। बालिका निद्रां कृतवती। सा देवालयं गतवती। अहं काशीनगरं गतवती। भवन्तः कुत्र कुत्र गतवन्तः वदन्ति वा? वदतु। अहं पुरीं गतवती। अहं डुवर्सं गतवती। किम्? अहं डुवर्सं गतवती। समीचीनम्, उत्तमम्। अहं काशीं गतवती। उत्तमम्। অধুনা কাশিম নগরে উপস্থিতवान्। गतवान् गतवान्। पश्यतु, पठति पठितवती, खादति खादितवती, क्रीडति क्रीडितवती। पतति पतितवती। एकः बालकः, एका बालिका, एकं पुष्पम्। एकः एका एकं। वदन्तु वदन्तु। एकः बालकः बालकः, एका एका बालिका, बालिका, एकं पुष्पम्, एकः वृक्षः, एका बालिका, एकं फलम्। समीचीनम्। एकः एका एकं। सिक्थवर्तिका। अहं शब्दं वदामि, भवन्तः एकः एका एकं योजयन्तु। सिक्थवर्तिका। एका स्निग्धवर्तिका। छात्रा। एका छात्रा। मन्दिरम्। एकं मन्दिरम्। एकः एका एकं। वदतु। एकः एकः एका एकम्। इदानीं बालकः गच्छति। अत्र बालकद्वयं गच्छति। बालकद्वयं गच्छति। ম্যাম, যদি বালক কৌ গচ্ছতঃ বলি তাহলেও তো একই। आम्, अर्थः समानः, अर्थे भेदः नास्ति। बालिकाद्वयं, पुष्पद्वयं, फलद्वयं, वृक्षद्वयं, स्थालिकाद्वयं। द्वयं शब्दं लिखित्वा अनन्तरं द्वयम् इति योजयतु। पुस्तकद्वयम्।
पुनः वदतु। पुस्तकद्वयम् अपरः कोऽपि? चषकद्वयम् समीचीनम्। ম্যাম লেখনী দ্বয়ম দ্বয়ম হবে নাকি পুস্তক দ্বয়ম হবে? হ্যাঁ আরেকবার বলুন। পুস্তকা দ্বয়ম হবে নাকি পুস্তক দ্বয়ম হবে? पुनः एकवारं वदति वा? ম্যাম পুস্তকা দ্বয়ম হবে নাকি পুস্তক দ্বয়ম হবে? পুস্তক আকার এখানে আসবে না, শুধু ময় হাসন্তটা বাদ যাবে, যা বিসর্গ আছে বিসর্গটা বাদ যাবে। बालकद्वयं बालकत्रयम् एवं। पुनः त्रयः बालकाः। कति बालकाः? त्रयः बालकाः। तिस्रः बालिकाः। त्रीणि पुष्पाणि। त्रयः तिस्रः त्रीणि। त्रयः तिस्रः त्रीणि। त्रयः वदन्तु मया सह। त्रयः तिस्रः त्रीणि। अहं शब्दं वदामि, योजयतु। बालकाः बालकत्रयः बालकः शिक्षकाः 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 पुष्पाणि त्रीणि पुष्पाणि त्रीणि पुस्तकानि फलानि त्रीणि फलानि पुस्तकानि त्रीणि पुस्तकानि स्थालिकाः स्थालिकाः मापिकाः मापिकाः नद्यः नद्यः गृहिण्यः गृहिण्यः पाचिका पाचिकाः लेखिकाः लेखिकाः। तर्हि पुनः एकवारं वदामः। त्रयः पुंलिङ्गे त्रयः, स्त्रीलिङ्गे तिस्रः, नपुंसकलिङ्गशब्दाः भवन्ति चेत् त्रीणि। चत्वारः वृक्षाः, चतस्रः स्थालिकाः, चत्वारि फलानि। चत्वारः चतस्रः चत्वारि। पुनः एकवारं वदन्ति वा? चत्वारः चतस्रः चत्वारि। वृक्षाः चत्वारः वृक्षाः। ग्रन्थाः चत्वारः ग्रन्थाः। চারের উচ্চারণটা আরেকবার বলুন না। किं पुनः एकवारं वदतु। এই চতুরাহ এইগুলো একটু আরেকবার বলুন না, উচ্চারণটা বুঝতে পারলাম। चत्वारः चतस्रः चत्वारि। वृक्षः पुंलिङ्गशब्दः अतः चत्वारः। स्थालिका स्त्रीलिङ्गशब्दः अतः चतस्रः। फलं नपुंसकलिङ्गशब्दः अतः चत्वारि। चत्वारः चतस्रः चत्वारि।
पञ्चबालकाः पञ्चबालिकाः पञ्चफलानि पञ्चफलानि पञ्च भोजनवस्तूनां नामानि जानीमः। वयं भोजनं कुर्मः, भोजने किं किं भवति पश्यतु। पायसं, पोलिका, अन्नं, रोटिका, पर्पटः, अवलेहः। मैम पुनः वदतु। मैम देखा जाच्छे न। स्क्रीन् न दृश्यते। एतस्य न स्क्रीन्शाट् दृश्यते, न दृश्यते मैम। ओहो, अस्तु, एकवारं वदामः। एकः, एका, एकम्। एकः एका एकम्। एकः बालकः, एका बालिका, एकं फलम्। एका बालिका एका एकम। अनन्तरं द्वयं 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 बालकद्वयं बालिकाद्वयं फलद्वयं। बालकद्वयं बालिकाद्वयं फलद्वयं। फलद्वयं। मैम स्क्रीन न दृश्यते। किञ्चित् मम लैपटॉप तः स्क्रीन् आगतमस्ति। लैपटॉप मध्ये पुनः कनेक्शन न भवति, तदर्थं दर्शयितुं किञ्चित् क्लेशः। अहं प्रयत्नं कुर्वती अस्मि। त्रयः वदतु। मैम पुनः वदतु, भोजनं कुत्र कुत्र अस्ति? तद् अहं पुनः आगामिदिने पाठयामि, चिन्ता मास्तु। अस्तु अस्तु। भोजनस्य यद् यदस्ति तत् पुनः अहं दर्शयिष्यामि, पाठयिष्यामि। इदानीम् एतस्य किञ्चित् अभ्यासं कृत्वा अग्रे भिन्नविषयं पठामः। त्रयः, तिस्रः, त्रीणि वदन्तु। त्रयः, तिस्रः, त्रीणि। त्रयः शिक्षकाः, तिस्रः महिलाः। त्रयः शिक्षकाः, त्रयः शिक्षकाः, तिस्रः महिलाः, महिलाः, त्रीणि पुष्पाणि, फलानि। समीचीनं, त्रीणि पुष्पाणि, फलानि। इदानीं चत्वारः गायकाः, चतस्रः गायिकाः, चत्वारि नगराणि। मैम आपने की कोनो स्क्रीन शेयर करेছে? बालकः, चत्वारः बालकः, चतस्रः बालिकाः, चत्वारि बाहुनानि। उत्तमम्। अनन्तरं पञ्चारभ्य सर्वं समानम्। एकतः चतुर्पर्यन्तं पुंलिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग
भेदाः सन्ति अनन्तरं पञ्चारपि अपि प्राप्यते पञ्चबालकाः पञ्चबालिकाः पञ्चफलानि सर्वत्र पञ्चसन्ति अस्तु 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 मैम एकां कथां शृणुमः वा अस्तु मैम इतः पूर्वम् अहं कथां श्रावितवती अस्तु इतः पूर्व मेरे आगे আমি এই ক্লাসে গল্প বলেছি সংস্কৃত গল্প হ্যাঁ ম্যাম কাকস্য কথা কাকস্য কথা कृष्णार्थ काकस्य कथा कृष्णार्थः काकस्य कथा अद्य श्रीगालस्य कथां शृणुमः आं महोदय धूर्तः श्रीगालः एकस्मिन् दिने प्रातः एकः काकः एकं मांसखण्डं प्राप्तवान् एकः काकः एकं मांसखण्डं प्राप्तवान् सः वृक्षस्य उपरि उपविष्टवान् काकः उपविश्य चिन्तयति अद्य प्रातः उत्तमं भोजनं प्राप्तवान् सः किं चिन्तयति उत्तमभोजनं चिन्तयति अद्य प्रारब्धे उत्तमं भोजनं प्राप्तवान् प्राप्तवान् प्रातःकालः अस्ति उत्तमं भोजनं मांसखण्डं प्राप्तवान् नाम न श्रूयते हरि ओम हरि ओम काकः वृक्षस्य उपरि उपविष्टवान् अधः एकः श्रीगालः आसीत् अधः कः आसीत् अधः एकः श्रीगालः आसीत् अधः एकः श्रीगालः आसीत् श्रीगालः पश्यति वृक्षस्य उपरि एकः काकः अस्ति काकस्य मुखे मांसखण्डः अस्ति श्रीगालः चिन्तयति कथम् अहं मांसखण्डं स्वीकरोमि श्रीगालः किं चिन्तयति अहं कथं मांसखण्डं स्वीकरोमि सः काकं वदति भो काकराज भवतः कण्ठस्वरः अतीव मधुरः श्रीगालः किं वदति भो काकराज भवतः कण्ठः अतीव सुन्दरम् मधुरम् अतीव मधुरः यदा काकः मांसखण्डं
खादितुम् इच्छति तदा एषः शृगालः पुनः वदति भो काकराज भवतः कण्ठस्वरः अतीव मधुरः एकं गीतं गायतु तदा सः काकः चिन्तयति मम कण्ठस्वरः सुमधुरः तर्हि एकं गीतं गायामि शृगालः वदति अहमेकं गीतं गायामि एवं चिन्तयित्वा काकः किं कृतवान् मुखम् उद्घाटितवान् काकस्य मुखे मांसखण्डः आसीत् यदि मुखम् उद्घाटयति तर्हि मांसखण्डः कुत्र भविष्यति कुत्र गमिष्यति अधः गमिष्यति अधः पतिष्यति तदा मांसखण्डं स्वीकृत्य शृगालः पलायनं कृतवान् शृगालः किं कृतवान् पलायनं कृतवान् तदा काकः चिन्तयति अहो मम मूर्खता कथायाः अर्थः स्पष्टः वा स्पष्टम् आं महोदय एकः काकः अस्ति एकः शृगालः अस्ति भवन्तः गृहे लिखन्तु लघु लघु वाक्येन लिखन्तु अधिकं बृहत् वाक्यं मास्तु लघु लघु वाक्यं चिन्तयतु अनन्तरं लिखतु आम् किं लिखिष्यन्ति गृहे आं महोदय लिखामि अस्तु काकस्य कथा अनन्तरं শোনা যাচ্ছে না ম্যাম শোনার খুব প্রবলেম ম্যাম কিছু বলছেন শোনা যাচ্ছে ম্যাম শোনা যাচ্ছে না ম্যাম বুঝতে পারছি না আস্তে আস্তে শোনা যাচ্ছে একটু শোনা যাচ্ছে না প্রবলেম হচ্ছে ম্যাম খুব আস্তে ভীষণ আস্তে জুলি চ্যাট বক্সে একটু লেখো না আচ্ছা দাঁড়াও লিখছি হরিওম ম্যাম খুব আস্তে অনেকটা আমরা শুনতে পারিনি अहं श्रोतुं न शक्नोमि किम् नेटवर्क समस्या कारणेन एवम् अस्ति इदानीं श्रूयते वा पुनः वदतु महोदय श्रूयते हरिओम हरिओम हाँ मैम श्रूयते अनन्तरं किं करोति काकः अत्र पश्यति जलं नास्ति तत्र पश्यति जलं नास्ति काकः दूरं गच्छति तत्र एकः घटः अस्ति काकः पश्यति घटे किञ्चित् जलमस्ति काकः किं पश्यति
काकः काकः घूरं घटे पश्यति जलमस्ति किञ्चित् किञ्चित् जलमस्ति। जलमस्ति। किञ्चित् जलमस्ति किञ्चित् काकः समीचीनं किञ्चित् जलम् अस्ति। काकः चिन्तयति कथं जलं पिबामि। अनन्तरं काकः पश्यति पार्श्वे शिलाखण्डाः सन्ति। काकः शिलाखण्डम् आनयति घटे स्थापयति। शिलाखण्डम् आनयति घटे स्थापयति। जलम् उपरि उपरि आगच्छति। काकः सन्तोषेण जलं पिबति। काका इति वदति गच्छति। अस्तु, एवं कथाद्वयं लेखनस्य अभ्यासं करोतु। लेखनस्य अपेक्षया वदतु, किञ्चित् लिखित्वा अनन्तरं वारं वारं कथनस्य अभ्यासं कुर्वन्तु। अस्तु। आं मैम। कुत्रापि कस्यापि समस्या अस्ति, अवगमने क्लेशः कष्टं? প্রথমে দিকে বলছিলেন বাংলা বললে ভালো হতো, এখন আর মনে হচ্ছে বাংলা বলতে হবে? না ম্যাম, না ঠিক আছে, নেটওয়ার্ক সমস্যার জন্য যোগাযোগটা সমস্যা। হ্যাঁ, আজকে আমার নেটওয়ার্কের খুবই প্রবলেম। আমাদেরও ম্যাম, আমিও বাইরে আছি। अहमपि बहिरुपविश्यैव पाठयामि। एकवारम् अन्तः गच्छामि, नेट्वर्क् गच्छति, पुनः बहिरागच्छामि। अहमपि अधुना वाराणसी इति नगर्यां वसति। ओहो, एवं वा? वाराणस्याम्? आम्। ओ, विश्वनाथदर्शनाय? विश्वनाथदर्शनाय। विश्वनाथदर्शनम् अभवत्? अद्य न भविष्यति, कल्यः दर्शनं करोमि। श्वः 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 दर्शनं भवतु। समीचीनम्। इदानीं बहु सम्यक् अवगतम्। बेनारसं घाटं शोभनम् अधुना आरती। ओ, गंगा आरती दर्शनम्। ক্লাসের জন্য আমি দর্শন নাম করতে পারলাম না। স্বः দর্শনম করোতু। হ্যাঁ, আমি বহুবার দেখেছি বলে আমি ক্লাসটাকে একটু গুরুত্ব দিলাম। अस्तु अस्तु, समीचीनम्। अस्तु, अद्य अत्रैव समापयामः। शान्तिमन्त्रं कः अपि जानाति वा? कोऽपि वक्तुं शक्नोति शान्तिमन्त्रं? जानामि। अस्तु, तर्हि महोदय भवान् करोतु शान्तिमन्त्रम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। शान्तिः शान्तिः शान्तिः। अस्तु, शुभरात्रिः, पुनर्मिलामः।